हरिः तयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातु भेषजम् शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिम् विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदग सर्वम् यद्भूतम् यच्च भव्यम् भूतामृतत्वस्येषा नः यदन्नेनातिरोहति एतावानस्य महिमा ततोज्जायाग्रश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादूर्धौ दैत्पुरुषः शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुम् देवदेवम् अनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिगो भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् येष मे सर्वधर्माणाम् धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो जगन्नाथ
Krishna Hare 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 Rama Hare Rama देखा उसके जाएगा अरे तो के पैसे तुमका ये बात इतन करे जवान करना पड़ेगा चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः
As we have witnessed already, that the children will hear, and I have decided as the Guru Puja is to be performed already. वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महातिदृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वसिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा सन्ततः सप्तमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुक्तिः सत्कर्ता सत्कृतः साधुर्यः नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मीर्महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षितिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्युतिः अमृतांशोद्भवो भानुर्शशबिन्दुः सुरेश्वरः औषधं जगदस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामकृतप्रभुः युगादिकृत्युगाबद्धो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डीनः शोभृशः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासमानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरी जनेश्वरः अनुकूलः शतावर्तः पत्नीपत्नीविभीषणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महद्विरुद्धो वृद्धात्मा महाक्षो वर्णध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः Now I'll ask Mr. Rajen Harad, who is very instrumental in organizing this event. I'll ask him to please, we have some gift with us, to please give away the gift to the honored guests.
Without you having here, it was we wouldn't have made it. But in any case, now time has come that we do appreciate and thank the Honourable Minister and the honest guest for taking time out to grace us. And I request the Honourable Minister, please, to come forward and say a few words. The Minister. Can I commence by acknowledging the traditional owners of the land on which we meet and pay my respects to their elders past and present. Can I thank Govindan Das for that introduction? Can I also acknowledge the other distinguished guests that are here, Harry Deo, Satya Nayan, Rajendra Kumar, Wendy Waller, of course, a good friend of mine who will be on council after September and will probably be the mayor. Ladies and gentlemen, thank you for inviting me along today. Today is a good day to show why Liverpool is such a great place to be. The core of being an Australian is that, with the exception of Aboriginal people, you or your ancestors have come from somewhere else to this land in the last couple of 100 years. One of the distinguishing features of this country is that we are a country made up of migrants who come from one part of the world and come to this part of the world to make this their home. Through the mixture, the living together of a whole range of different communities from different parts of the world. We still got some chairs left, please. Come and take a seat. The festival of chariot, means Rath Yatra, was introduced to the Western countries by His Divine Grace, A.C. Bhaktivedanta Swami Srila Prabhupada, founder Acharya of International Society for Krishna Consciousness, means ISKCON. In Australia, it was first held in Melbourne in the year 1974, and thereafter in Sydney, Gold Coast, Byron Bay, Perth, Wollongong, Newcastle, Campbelltown, last year in Liverpool, again this year in Liverpool. The Vedic scriptures state that anyone who sees Lord Jagannath, of course, Jagannath means Lord of Universe, who pulls his chariot, achieve immense spiritual benefit, attaining liberation from material world into eternal blissful pastime of Lord. If anyone sees Lord Jagannath, Lady Subhadra, their sister, and the elder brother Balram, also known as Baldev, then he does not have to take birth again in this material world. Befitting the sentiments of its origin, Festival of Chariot or Rath Yatra also serves as reunions for devotees, as for others who come from far and wide to participate. And
श्रीमती भक्ति गौर भक्त वृंदा जायते जय श्री कृष्ण चैतन्य प्रभु नित्यानंद अद्वैत गदाधर श्रीवासदि गौर भक्तवृंद
Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Rama Rama, Hare Hare, Krishna Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna. Don't go back. Go left back. Go from that mark. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Hare Hare, Hare Krishna, Hare Krishna, Bhajitamastu Mavitri Sambhahe. Om Shanti, Shanti, Shanti. Jai Shri Krishna Chaitanya Prabhu Nityananda, Shri Advaita Gadadhara, Srivasadi Shri Gaura Bhakta Vrinda. Hare Krishna, Hare Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Om. Kadachitalimbita vipina sangita taralo, muda virinari badana kamalakshwada madhupa. Rama Shambho Brahma Marapati Ganesha Bado Jagannath Swami Nayana Padagami Bhavatume Uje Sabjive Shirasi Shikipincham Karitade Rama Rama Hare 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 Sada Shubhakna Vanavagati Lila Parijayo Krishna Hare Jagannath Swami Nayana Padagami Hare Rama Bhavatume Maham Hare Stire Karuche Niroshikare Boshan Prasadanta Sahaja Balabhadrena Balina Krishna Hare Hare Rama Hare Rama Nayana
शङ्करुमुख सुरेन्द्रैराराध्य श्रुतिगणशिखागिरचरितो जगन्नाथ स्वामी नयन पथहरे भवतु मे रथारूढो गच्छन् पतिविनीत भूदेव पतले हरे राम राम हरे हरे बंधु सकल जगदं सिंधु सदय जगन्नाथ स्वामी नयन पथगामी भवतु मे परम ब्रह्मा पीर कुबल फुल नयनो निवासी नीलाद्र नीत हरे कृष्ण राधा कृष्ण हरे हरे जगन्नाथ स्वामी हरे राम भवतु मे राम राम हरे जाते राज्यं न च कनकमाणिक्य विभवम् न जाते रम्यं सकल जन काम्यं वरवधूं सदा काले काले प्रमथपतिना गिरचरितो जगन्नाथ स्वामी नयन पथगामी भवतु मे हरे कृष्ण हरत्वं हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे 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 कृष्ण चरणो निश्चितमिदं जगन्नाथ स्वामी हरे हरे राम भवतु मे इदं हरे कृष्ण पुण्यं हरे कृष्ण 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 हरे हरे सर्व पाप हरे राम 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 हरे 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 कृष्ण परमं पदं सदा पश्यन्ति श्रयो दिवचक्षुरादताम् तद्विप्रासविमन्यवोजपिबन्त विष्णु कृष्ण हरे परमं पदं हरे राम राम हरे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि श्री गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरि ओम पुष्पं वेदं पुष्पवा प्रजवा हरे कृष्ण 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 हरे हरे राम राम हरे हरे प्रजवान् भवति एवं वेदं योपामायतं हरे वेदं कृष्ण कृष्ण हरे हरे राम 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 हरे हरे आयतनवान् भवति अग्नेरायतनं वेदम् आयतनवान् भवति आपो अग्निरायतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति आयुर्वपमायतनम् आयतनवान् भवति योपायोरायतनं वेद आयतनवान् भवति हरे
धनवान भवति इसको ऐसे ही तोड़ना पड़ेगा। चरण बहुत बड़ा हो तुम्हारे लिए माला बना कर रखा गया बट तुम आया नहीं।
बोले कृष्ण की मौका नहीं लगी यार। पथगामी भवतु मे नयन पथगामी भवतु मे जय जगन्नाथ जय जय राम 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 हरे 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 कृष्ण हरे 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 राम हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम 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 बैटरी चार्ज करके लेकर आए, 2 बैटरी फ्लैट होगा दोनों। बंद करेगा थोड़ा जल्दी बैटरी वही तो करेगा।
राम हरे राम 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 हरे हरे। बैठो या हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे